ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि सद्गुरुं तं नमामि। त्रिचत्वारिंशः अध्यायः। सिंथेः ब्राह्मसमाजे शरदृतुमहोत्सवे चतुरशीत्युत्तर अष्टादशशततमवर्षस्य अक्टोबर् मासस्य नवदशः दिनाङ्कः कार्तिकशुक्लप्रथमा भानुवासरः। ब्राह्मभक्ताः सर्वे सिंथेः ब्राह्मसमाजम् आगताः सन्ति। अद्य शरदृतोः महोत्सवः। वेणीमाधवपालस्य मनोहरे उद्याने ब्राह्मसमाजस्य अधिवेशनं प्रचलितुम् अस्ति। प्रातःकालीनानि उपासनादि सर्वाणि समाप्तानि सन्ति। परमहंसः अपराह्णे सार्धचतुर्वादनसमये तत्र आगत्य सभाङ्गणे उपविष्टवान्। भक्ताः तं पर्यवारयन् समाजगृहं महोत्सवकारणात् शोभमानमस्ति। तत्र तत्र विविधवर्णानां पताकाः दोधूयमानाः सन्ति। द्वाराणि तोरणैः अलङ्कृतानि सन्ति। तत्र तत्र नयनरञ्जकसस्यानि वृक्षाः च सन्ति। समीपे एव विद्यमानस्य सरोवरस्य स्वच्छसलिले शरदृतोः सुनीलनभोमण्डलं प्रतिबिम्बितमस्ति। उद्यानस्य उभयपार्श्वयोः फलपुष्पभरितानां वृक्षाः सस्यानि च पङ्क्तिशः सन्ति। अद्य पुनः भक्तानां कृते परमहंसवचनामृतश्रवणसुयोगः। पुरा वेदकालस्य आर्यऋषीणां मुखात् यानि वचनानि आगतानि तानि एव कुरुक्षेत्रे भगवतः श्रीकृष्णस्य मुखात् भगवद्गीतारूपेण आगतानि आसन्। येसुक्रिस्तस्य मुखात् तस्य धीवरजातीयनिरक्षरकुक्षीणां द्वादशशिष्याणां कर्णेषु पतितानि आसन्। इदानीं नररूपधारि परमसन्यासि भक्तवत्सल ब्रह्मलीन हरिप्रेमोद्विग्न परमहंसस्य मुखात् तानि वचनानि आगमिष्यन्ति। अद्य भक्तानां कृते परमहंसस्य वचनसुधाश्रवणस्य
सुयोगः परमहंसः सभांगणे उपविश्य बहु सुंदरतया निर्मितां समाजवेदिकां प्रति दृष्ट्वा सपदि प्रणामं कृतवान्। वेदिकायां भगवतः कथा कीर्तनं प्रचलति, अतः सः भावयति वेदिका एकं पुण्यस्थलम्, अच्युतस्य कथा कथनं तत्र भवति इति हेतोः तत्र सर्वतीर्थानां समागमः भवति इति। कोर्ट दर्शनेन केस जज च स्मरणे आगच्छतः, तथा एव इदं हरिकथा श्रवणस्थानं दृष्ट्वा परमहंसे भगवतः उद्दीपनं जातमस्ति।